Sri Gurubhyo Namaha. The person born out of Kartiga, Uttram and Uttaradam star has to chant this mantra 6 times every day to beget everything in his life. ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रतेना देवो याति भुवना विपश्यन् हिरण्ययेन सविता रतेना देवो याति भुवना विपश्यन् हिरण्ययेन सविता रतेना देवो याति भुवना विपश्यन् ॐ भगवते आदित्याय नमः ॐ भगवते आदित्याय नमः ॐ भगवते आदित्याय नमः अग्निं धूतं वृणीमहे होतारं विश्ववेदसम् अग्निं धूतं वृणीमहे होतारं विश्ववेदसम् अग्निं धूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अस्य यज्ञस्य सुक्रतुम् अस्य यज्ञस्य सुक्रतुम् ॐ अग्नये नमः ॐ अग्नये नमः ॐ अग्नये नमः येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदा येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदा निष्क्रीतोऽयं यज्ञियं भागमेतुराय स्पोषाय यजमानस्य सन्तो निष्क्रीतोऽयं यज्ञयं भागमेतुराय स्पोषाय यजमानस्य सन्तो निष्क्रीतोऽयं यज्ञयं भागमेतुराय स्पोषाय यजमानस्य सन्तो ॐ पशुपतये नमः ॐ पशुपतये नमः ॐ पशुपतये नमः ॐ अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः ॐ अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः ॐ अधिदेवता प्रत्यधिदेवता सहिताय भगवते आदित्याय नमः ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविधा रथेना देवो यादिभुवना विपश्यन् अग्निं धूतं वृणीमहे होदारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामिषजद्युपदाम् निष्क्रीधोऽयं यज्ञियं भागमेतुरायत्पोषा यजमानस्य सन्धो ॐ अधिदेवता अग्निः प्रत्यधिदेवता पशुपतिसहित भगवते आदित्याय नमः।